मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं मुह्यच्छते। इतः प्राक् अस्माकं हल्सन्धिप्रकरणं समाप्तम्। इतः परं विसर्गसन्धिप्रकरणम् आरभ्यते। ततः स्वादिसन्धिः इति भवति। तावता अस्माकं पञ्चसन्धिभागः पूर्णतां नेष्यति। प्रायः एकविंशति सूत्राणि आहत्य सन्ति, मध्ये कानिचन वार्तिकानि तद्रीत्या अस्ति। एवमस्ति। अतः प्रकृते इदानीं विसर्गसन्धिप्रकरणस्य आरम्भः क्रियते। तस्मात् विसर्गसन्धिप्रकरणे आदौ विसर्जनीयस्य सः इत्युक्त्वा हल्सन्धिप्रकरणे एव प्रसङ्गात् यद् निरूपितमासीत् तदिदानीं पुनः स्मारयति। यतोहि विसर्गसन्धिप्रकरणं किल, तर्हि प्रकरणानुरोधात् इत्यर्थः। नाम विसर्गसन्धिप्रकरणमेव इदं वर्तते इति हेतोः पूर्वं यः विषयः उक्तः विसर्गसम्बद्धः, तर्हि कुत्र उक्तः इत्युक्ते विसर्जनीयस्य सः इति संस्कृत इत्यादिषु यदा अस्माभिः प्रक्रिया दृष्टा तत्र इदं सूत्रम् आगतमासीत्। तत् संस्मार्य इदानीं तत्र अग्रे गच्छति विसर्जनीयस्य सः। तस्य उदाहरणमपि ददाति। तत्र तु विसर्जनीयस्य सः इति प्राप्ते इत्यादि रीत्या तत्र आसीत्। अस्तु, अत्र तु उदाहरणं लिखति विष्णुस्त्राता इति। विष्णुः त्राता, कः अर्थः आसीत् तत्र विसर्जनीयस्य सः इत्यत्र? खरि विसर्जनीयस्य सः स्यात्, एवं किल। खरि विसर्जनीयस्य सः स्यात् इति कृत्वा तत्र इदानीं पश्यन्तु, विष्णुस्त्राता इत्यत्र विष्णुः विसर्गः वर्तते, ततः परत्वेन त्राता इत्यत्र तकारः खर् भवति किल। अतः खरिपरे विसर्जनीयस्य सत्वं भवति, सकारः भवति इति विष्णुस्त्राता इति रूपम् आगच्छति। आरम्भात् यदा द्रष्टव्यं तर्हि विष्णुः कथं सम्पद्यते, विष्णुस्सु इति भवति आरम्भे, सुप्रत्ययः। सशुषोरुः इति ऋत्वं खरवसानयोर्विसर्जनीयः इति विसर्गः भवति। तदा इदानीं विसर्गस्य सत्त्वविधायकं सूत्रमिदं विसर्जनीयस्य सः इति। इदानीं किमर्थम्, अन्यच्च एकं कारणमस्ति। एतत् सूत्र उपन्यासेन प्रकृते किं करोति, अग्रे अस्य अनुवृत्तिर्वर्तते अग्रिमसूत्रेषु इति कृत्वा इदमपि एकं प्रयोजनम्। अस्तु, तर्हि अग्रिमसूत्रं वर्तते शर्परे विसर्जनीयः। शर्परे विसर्जनीयः इति। तर्हि शर्परे इति बहुव्रीहिसमासः किल। शर्परः यस्मात्, तर्हि अन्यपदार्थः कः, यस्मात् परत्वेन शर् वर्तते इत्युक्ते खरवसानयोर्विसर्जनीयः इत्यतः खरि इति अनुवर्तते। अनन्तरं विसर्जनीयस्य इति पूर्वसूत्रात् विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति षष्ट्यन्तम् अनुवर्तते। तर्हि विसर्जनीयस्य खरि, शर्परे खरि इति। शर्परे सप्तमी बहुव्रीहि वर्तते इति कारणात् अन्यपदार्थः कः भवति, खर् भवति। तर्हि शर्परे खरि विसर्जनीयस्य किं भवति, प्रकृते लिखितं सूत्रे एव विसर्जनीयः इति प्रथमान्तमत्र। तर्हि शर्परे खरि विसर्जनीयस्य विसर्जनीय एव भवति। तर्हि विसर्जनीयस्य विसर्जनीय एव नाम विसर्गस्य विसर्ग एव भवति इति कथनस्य किं तात्पर्यम्? यदा उच्यते यथावद् वर्तते इत्युक्ते अन्यादृशविकारः न भवति, अन्यादृशः आदेशो वा न भवति इति वक्तव्यम्। अन्यत् न किञ्चित् प्राप्नोति इति तात्पर्यम्। एवं यथा कस्मैचित् लोके उच्यते एवमस्ति, तर्हि भवतः सविधे एवमस्ति, एतदेव भवति इत्युक्ते पुनः नान्यत् इति। तद्वत् विसर्जनीयस्य विसर्जनीय एव। अतः विसर्जनीयस्य विसर्जनीय एव भवति। तर्हि किं भविष्यति, अन्यत् न किञ्चित् प्राप्नोति। किं न प्राप्नोति तदपि ज्ञातव्यं किल। अतः पश्यन्तु, शर्परे खरि विसर्जनीयस्य विसर्जनीयः न तु अन्यत्। किं तस्य फलं, यदा भवद्भिः उच्यते एतस्य एतदेव भवति, तर्हि नियमः जातः खलु एकरीत्या, इदमेव भवति तर्हि नान्यद् भवति, व्यावृत्तिरपि फलं नियमस्य। तर्हि प्रकृते कुत्र व्यावृत्तिः इत्युक्ते कः सरुः
घनाघनक्षोभणः इति वर्तते। इह यथा यथं सत्त्वं जिह्वामूलीयश्चन इति। तत्र पश्यन्तु कः सरुः एतत् पूर्वमागतं। सरुः नाम खड्गमुष्टिः इति पूर्वमागतं किल। उप्पोः कप्पो इत्यत्र उप्पोः कप्पौ च इत्यत्र इदमासीत्। तेन वासक्षोमम् इत्यादौ इत्यादिरीत्या अतः कत्सरु इत्यादिषु किं भवति। सरुः नाम खड्गमुष्टिः इत्युच्यते। खड्गः भवति खलु असिः तस्य ग्रहणाय यत् तत्र एवं रौण्ड् भवति तत्र तदेव तरु इति शब्देन उच्यते। तर्हि कः सरुः अत्र पश्यन्तु कः सरुः इत्यत्र तकारः वर्तते स च भवति खर् एवम् अनन्तरमस्ति सकारः सः भवति शर्। तर्हि शर्परे खरि शर्परे खरि इदानीं सामान्यतया खर्वर्णमात्रम् अस्ति इति मन्यता। तर्हि तत्र खरि विसर्जनीयस्य सः स्यात् यथा तत्र उक्तं। परन्तु यदा शर्परः खर् भवति तदानीं तु विसर्ग एव। तर्हि कः सरु इत्यत्र किं वा प्राप्नुयात् इत्युक्ते सत्त्वं प्राप्नोति विसर्जनीयस्य सः इति सामान्यसूत्रं किल। नाम तत्र शर्परे खिल इति नास्ति खर् मात्रमस्ति चेत् पर्याप्तम्। अतः खर्वर्णः तकारः वर्तते तर्हि तावन्मात्रेण तत्र सिद्ध्यति इति कृत्वा सत्त्वं तत्र प्राप्नोति। घनाघनक्षोभणः इत्यत्र पश्यन्तु कषः संयोगे क्ष इति भवति किल। तर्हि ककारः भवति खर् षकारः भवति ष। तर्हि खर्परेशरि इत्यत्रापि घनाघनक्षोभणः इत्यत्रापि विसर्ग एव भवति। किं तर्हि तत्र प्राप्नोति अन्यद् इत्युक्ते कुप्वः कप्पौ च क्वः कप्पौ च इति अस्ति। तत्र जिह्वामूलीयः प्राप्नोति तदेव तत्र उक्तमासीत् कवर्गे पवर्गे च परे इति किल। कवर्गे पवर्गे च परे कुप्वोः इति नाम विसर्जनीयस्य कप्पोः इत्यनेन कवर्गः पवर्गः विवक्षितः आसीत्। चिन्ता नास्ति तत्र इदानीमेव खलु आरम्भः। अतः कवर्गे पवर्गे च परे विसर्जनीयस्य जिह्वामूलीय भवति इत्युक्तमासीत्। जिह्वामूली उपद्मानि अत्र प्रकृते ककारः अस्ति कवर्गः अतः जिह्वामूलीयः प्राप्नोति स च वार्यते। तर्हि उच्यते तत्र विसर्गोऽपि प्राप्नोति किल। विसर्ग एव इष्टः इत्युक्ते तत्र जिह्वामूलीयः भवति विसर्गश्च भवति एवं जिह्वामूलीयोऽपि विधीयते विसर्गोऽपि विधीयते अपेक्षते तु प्रकृते विसर्गमात्रम्। अतः कुप्पो कप्पौ च इति सूत्रं बाधित्वैव अनेन सूत्रेण तत्र विसर्गस्य विसर्ग एव क्रियते। तेन जिह्वामूलीयः न प्राप्नोति विसर्गस्तु तत्र इष्यते एव। अतः तत् सूत्रमेव बाध्यते अन्यथा किं स्यात् तत्र यथा प्राप्तं विसर्गः इष्यते इत्युक्ते तस्य बाधनं मा भवतु इति न अन्यथा जिह्वामूलीयो स्यात् किल। अतः उच्यते कः सरुः घनाघनक्षोभणः इत्यादिषु इह यथा यथं यथा यथम् इत्युक्ते यथा प्राप्तं यथाक्रमं यथा प्राप्तं यत् प्राप्नोति इति। एकत्र सत्त्वं प्राप्नोति एकत्र जिह्वामूलीयः प्राप्नोति तद्द्वयमपि न भवति। एतयोः द्वयोः उदाहरणम् एवं तस्मात् तदुक्तं। स्पष्टं किल। एवं सामान्यसूत्र विसर्ग विषयसूत्र नाम सूत्रं नाम इदानीं किमस्ति सामान्यसूत्रं पश्यन्तु विसर्जनीयस्य सः किं करोति खरिपरे विसर्गस्य इति। अत्र खरि मात्रमिति नास्ति खरि इत्यस्य विशेषणमपि अस्ति। खरिपरे विसर्जनीयस्य सत्त्वं भवति इति सामान्येन उच्यते परन्तु स एव खर् यदि शर्परः भवति तर्हि तस्मिन् शर्परे खरि अवगतं वा। तत्र विशेषणमस्ति सामान्यतया खर् तत्र न गृहीतः एवम् अतः सामान्यः खर् तत्र न गृहीतः अपि तु शर्परः खर् तत्र गृहीतः इति एतस्य अवकाशः न्यूनः तस्य अवकाशः अन्यत्रापि अस्ति। यत्र शर्परः खर् नास्ति केवलं खर् वर्तते तत्र तस्य प्रवृत्तिर्भवतु नाम एवम् अतः सामान्यविशेषयोः विशेषेण अनेन तत् सूत्रं बाध्यते।
हम्म? अनन्तरं वाशरी खरवसान्योर्विसर्जनीयः इति तु रेफस्य विसर्गं विदधाति विसर्जनीयस्य स इति सामान्यसूत्रं प्रकृते विसर्जनीयस्य सः तदेव उपन्यस्तं किल आरम्भे प्रकरणस्य आदावेव दीक्षितेन तदेव स्मारितं विसर्जनीयस्य सः विष्णुस्त्राता इति अतः सामान्यसूत्रं तद्भवति विशेषतया इदं सूत्रम् एवं तर्हि शर्परे विसर्जनीयः नाम शर्परे खरि एवम् इदानीं स्पष्टम् ओके वाशरी इतः परं सूत्रमस्ति वाशरी शरीपरे विसर्जनीयस्य विसर्जनीयः अत्र तावत् किमस्ति वाशरी इत्यत्र विसर्जनीयस्य इति अनुवर्तते नाम विसर्जनीयस्य सः इत्यस्मात् शर्परे विसर्जनीयः इत्यस्मात् विसर्जनीय इति अनुवर्तते एवं विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति षष्ट्यन्तं शर्परे विसर्जनीयः इति 8335 भवति तद् 8336 भवति अतः इतः विसर्जनीयः इति प्रथमान्तः अनुवर्तते तर्हि विसर्जनीयस्य विसर्जनीयः भवति कदा शरि पूर्वं खरि इति आसीत् इदानीं शरि इति वर्तते तर्हि भेदः आगतः आदौ खरि विसर्गस्य सत्वं ततः शर्परे खरि विसर्गस्य विसर्गः इदानीं विसर्गस्य विसर्गः अपेक्षते परन्तु शरि तु विकल्पेन इष्यते इत्यर्थः अवगतं किल तदुच्यते पश्यन्तु शरिपरे शरि इति सप्तमी तर्हि शर्वर्णेषु परेषु एवं तर्हि शरिपरे विसर्जनीयस्य यच्छष्टन्तमनुवृत्तं तत्र विसर्जनीयस्य नाम तस्य स्थाने विसर्गस्य स्थाने इत्यर्थः विसर्जनीयः एव वा स्यात् वा इति यत्र सूत्रे अस्ति विकल्पेन भवति इत्यर्थः उदाहरणं हरिः शेते हरिः शेते पश्यन्तु विसर्जनीयस्य विसर्जनीय एव इति उक्तं किल अतः हरिष्येते इत्यत्र यदा विसर्गस्य विसर्गः क्रियते तदानीम् ओके हरिः शेते इति रूपं यदा विसर्गस्य सत्वविधिः भवति तदानीं तु किं कर्तव्यं चुत्वं भवति चुत्वं चुत्वेन शकारः तत्र भवति यथा तत्र पश्यन्तु हरिः शेते नित्यवस्थायां विसर्गः वर्तते किल तर्हि विसर्गस्य स्थाने विसर्गः वक्तव्यः ष्टुत्वसन्धिः अस्ति रङ्गप्रियञ्जी तदेव उच्यते आदौ तावत् विकल्पेन अत्र किमर्थं विहितम् इत्युक्ते विकल्पेन आदौ विसर्जनीयस्य विसर्जनीयः एव न किञ्चित् अन्यत् इति आदौ सूच्यते परन्तु विकल्पेन किल तत् अतः यदा विसर्गस्य विसर्गः न भवति शरिपरे तदानीं किं स्यात् तदानीं हरिः शेते इति अस्ति किल तर्हि विसर्जनीयस्य सः इति सत्वं प्रवर्तते यदा सत्वं प्रवर्तते विसर्गस्य सकारः जातः तर्हि हरिस् शेते इति अस्ति हरिस् शेते इति वर्तते इदानीं किं कर्तव्यं स्तोः श्चुनाश्चु स्तोः चुनाश्चु सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ इति कृत्वा प्रकृते सकारः वर्तते शकारेण योगो भवति इति कारणात् सकारस्य स्थाने शकारः जायते हरिष्येते इति रूपं सिद्ध्यति एवं हरिः शेते हरिष्येते इति उदाहरणं शरिपरे विसर्जनीयस्य विसर्जनीय एव वास्य हरिष्येते हरिष्येते ततः वार्तिककारः आगच्छति यथा तत्र अस्माभिः किं कृतं शर्परे खरि विसर्जनीयस्य विसर्जनीयः तद्वदिदानीं वार्तिककारः कथयति खर्परे अवगतं वा खर्परे शरी वा विसर्गलोपो वक्तव्यः इति खर् तत्रापि तथैव खर्परे इत्युक्ते
खर परः यस्मादिति खरपरः तस्मिन् खरपरे। तर्हि अन्यपदार्थः कः? शरी इति। वा शरी इति सूत्रे इदं वार्तिकं पठितं। तर्हि खर्परे शरी तु यदा खर्परः शरी शर् भवति तदानीं खर्परे शरी विसर्गलोपः वा वक्तव्यः। विसर्गस्य लोपः वक्तव्यः तत्र। एवं नाम इदानीं पश्यन्तु, यद्यत् कार्यं प्राप्नोति सत्वं वा भवतु सत्वम् इत्यादिकं वा लोप इत्यादिकं यद् वक्तव्यं तत् सर्वं विसर्गस्य स्थाने जायमानः विधिः एव। हा? अतः अस्य प्रकरणस्य नाम भवति विसर्गसन्धिप्रकरणम्। तत्र खर् परे शरि वा विसर्गलोपो वक्तव्यः। खर् परे शरि वा नाम खर् परे शरि वा विसर्गलोपो वक्तव्यः इति अस्ति विकल्पेन। यतो हि वाशरी इति सम्पूर्णे इदं इति सूत्रे इदं वार्तिकं पठितवतः वार्तिके तत् सर्वं वर्तते। वाशरी इति तत्र एव इदं वार्तिकं पठितं। तर्हि पश्यन्तु, खर्परेशरी वा विसर्गलोपो वक्तव्यः। तर्हि खर्परेशरी विसर्गस्य लोप एव उच्यते। एवं यथा तत्र राम स्थाता रामः स्थता तथा वर्तते। तर्हि इदानीं रामः स्थाता रामस्थाता इति वर्तते किल। तत्र खर्परः शर् द्रष्टव्यः। शरी इति निमित्तं सप्तमी किल। शरी परे कीदृश शरी परे खर्परः यस्मात् तथा प्रकृते पश्यन्तु रामः स्थाता इति वर्तते। तर्हि सकारः भवति शर्, थकारः भवति खर्। तर्हि खर् परः यस्मात्, खर् नाम प्रकृते इदानीं थकारः, खर् नाम थकारः, परः यस्मात् कस्मात् सकारात्, तादृश नाम शर्वर्णात्, तादृश शर्वर्णे नाम खर् परे शरी वर्णे किं भविष्यति? विसर्जनीयस्य विसर्जनीय एव नाम सोरि विसर्गस्य लोपः भविष्यति। तर्हि विसर्गस्य लोपः इदानीं सोऽपि विकल्पेन यथा वाशरी इति सूत्रम् अनुवर्तते किल इति मया उक्तं। तस्मिन् सूत्रे इदं वाक्यम्। अतः विसर्गलोपो वा वक्तव्यः इत्येव उक्तं वार्तिककारेण। तर्हि रामस्थाता, तर्हि रामः स्थाता इत्यत्र सकारः परत्वेन वर्तते। अतः तत्र पश्यन्तु, रामः स्थाता इत्यत्र आदौ विसर्गस्य लोपः क्रियते। रामः स्थाता इत्यत्र एवं विसर्गस्य लोपः वक्तव्यः इत्युक्ते राम स्थाता इति अस्ति। यतः विकल्पेन इदं भवति। एवं विकल्पेन अयं लोपः जायते इति कृत्वा नित्यतया सोरि तत्र किं भवति, विसर्गस्य लोपः न जातः खलु। तर्हि रामः स्थाता इत्यस्ति। तर्हि विसर्जनीयस्य सः इत्यनेन सत्वं भविष्यति वा न वा? एवं शरि इति वर्तते किल। तर्हि शरि परे तु विसर्जनीयस्य विसर्जनीय एव इति वर्तते। तर्हि राम स्थाता इति तत्र किञ्चित् भेदः। खर् परे शरि विसर्गलोपः वक्तव्यः। यदा खर्परः शर् शरि खर्परे शरि विसर्गस्य लोपः न भवति तस्मिन् पक्षे, एवं तस्मिन् पक्षे वा शरि इत्यनेन विसर्ग एव भविष्यति इत्यर्थः। तस्मात् राम स्थाता रामः स्थाता। अनन्तरं द्वितीयम् उदाहरणमस्ति हरिस्फुरति। हरिः स्फुरति इति। किं तत्र हरिः स्फुरति, हरिः देव किल।
हरि स्फुरति हरिः स्फुरति तत्र अत्रापि पश्यन्तु समानास्तिर्वर्तते हरिशब्दात् या विभक्ति तत्र इदानीं किं क्रियते खर्परे शरी वा विसर्गलोपः किल तर्हि खर्परः स्फुरति इत्यत्र सकारः भवति खर् सोरि शर् इति खर्परे शरी इत्युक्तं तर्हि खर्परः यस्मात् शर्वर्णात् इति तर्हि स्फुरति इत्यत्र एवं स्फुरति इत्यत्र अकारः अस्ति किल अतः तस्मात् तत्र खर्परे शरी विसर्गस्य लोपः उच्यते तर्हि हरि स्फुरति इति वर्तते यदा विसर्गलोपः न भवति विकल्पेन तदानीं वाशरी इत्यनेन विसर्ग एव भविष्यति तस्मात् अन्यत् नास्ति पक्षे परन्तु अन्यदपि प्राप्नोति इति सूचयति इदानीं पक्षे विसर्गे सत्त्वे च त्रैरूप्यं पक्षे विसर्गे सत्त्वे च पक्षे विसर्गे सत्त्वे च यतो हि वाशरी इति विकल्पेन इत्युक्तं तर्हि यदा विसर्गः न भवति तदानीं किं कर्तव्यं विसर्गः एकत्र भवति सत्त्वम् एकत्र भवति इति विसर्गे सत्त्वे च त्रैरूप्यं त्रीणि त्रीणि रूपाणि अत्र भवन्ति एवं अतः विसर्गलोपाभावपक्षे वाशरी इति विसर्गे सति सविसर्गम् एकसकाररूपं तदुभयधातु सत्त्वे अस्ति द्विसकाररूपम् इति रूपद्वयम् ततश्च लोपपक्ष सिद्धो विसर्ग एकार रूप विसर्गेक एकसकार रूप संकलने त्रीणि रूपाणि जातानि ततः इदानीं पौच इति स्मारयति पुनः यतो तत्रापि चाद् विसर्गः इत्युक्तं किम् अतः विसर्गसन्धिसम्बद्धं कार्यं तत्र अस्ति इति कारणात् तत् प्रदर्शयति नाम कः करोति पश्यन्तु कः करोति एवम् अनन्तरं कः करोति एकत्र विसर्गः एकत्र एवं किल अतः कुक्वो कप्पौ च इत्यत्र कः करोति कः करोति कः खनति कः पचति कः पचति कः फलति कः फलति इति एतादृशरीत्या एवं रूपाणि उच्यन्ते कः प्रश्नः मकारः कुत्र मकारविषये कुत्र मकारः खरवर्णः मकारविषये नास्ति भोः रामस्थाता इत्यत्र सकारः वर्तते रामः इत्यत्र विसर्गः ततः सकारः सः भवति शर्वर्णः ततः थकारः सः भवति खर् तर्हि खर् परः यस्मात् शरी तादृशरीत्या रामः स्थाता इति वर्तते तत्र विसर्गस्य लोपः विकल्पेन वक्तव्यः अवगतं वा शिवरामजी अनन्तरं किं पृच्छन्ति तत्र हरिः स्फुरति उदाहरणे सत्वं न भवति हरिः स्मरति स्पृहति स्फुरति हरिः स्फुरति इत्यत्र अस्ति किल सत्वं तत्र सत्वमस्ति अग्रे एव लिखितं खलु कौमुदीकारेण पक्षे विसर्गे सत्त्वे च त्रैरूप्यं नाम एकं तु रूपं भवति हरिष्येते इति यथा अस्माभिः चुत्वसन्धौ पठितं आदावेव तर्हि रूपम् एकम् एवं नाम सकारघटि द्वितीयं भवति विसर्ग विसर्गे सत्त्वे च त्रैरूप्यम् एवं विसर्गे सत्त्वे च तर्हि विसर्गः भवति सत्त्वं च भवति एवं विसर्जनीयस्य सह तदानीं तत्र त्रीणि रूपाणि सम्पद्यन्ते इत्यर्थः